जयकार की, श्री भागवत भगवान की है आरती, पापियों को पाप से। कर्पूरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदावसन्तं। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धु च सखा त्वमेव, त्वमेव विद्या। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण कृष्ण कृष्ण। ॐ हरिः ॐ ॐ जघ्नेन जघ्नमयजन्तदेवास्तानि धर्माणि प्रथमान्यसन्नाते अनाकं महिमानः सचन्द्रद्रपूर्वी साध्यः सन्ति देवाः पात्रमध्ये स्थितं दोयं रामिदं केशवोपरि अङ्गलगमनुष्याणं सर्वपापं ब्रह्महत्यां विपोहति। ॐ हरिः ॐ जघ्नेन जघ्नमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन्नावते अनागं महिमानः सचन्द्रद्रपूर्वी साध्याः सन्ति देवाः। राजाधिराजाय प्रसय्य सायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यं कामेश्वरो वै श्रवणो ददातु। ॐ कुबीराय वै श्रवणाय महाराजाय नमः। ॐ विश्वतक्षकृत विश्वतोमुखो विश्वतो वावृत विश्वतस्मात् सम्भाव्यां नमति संवादत्रैर्द्या वा भूमि जनयन्त देवैकः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात्। अंजनी सुताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। सेवन्तिकावकुलचम्पकपाटलाब्जे पुण्यं गृजादिकरविरसहालपुष्पे बिल्वप्रभावतुलसीदलमञ्जरेवे त्वं पूजयामि जगदीश्वर मे प्रसीद। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिरमया दत्तं गृहाणां परमेश्वर दिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। सभी लोग अपनी जगह पर एक प्रदक्षिणा कर दीजिए। ओम जय तीर्थानि प्रचरन्ति श्रीकास्तानि खङ्गिणः तेखां सहस्रयोजने वधन्वानि तन्मसि यानि काञ्च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। बोले श्रीमद्भागवत महापुराण की, वेदव्यास भगवान की, बांके बिहारी लाल की, कृष्ण कन्हैया लाल की, शंकर भगवान की, सीता रामचंद्र भगवान की, गंगा मैया की, यमुना मैया की, सांचे दरबार की, सत्य सनातन धर्म की, धर्म के अधर्म का, प्राणियों में विश्व का, गौ माता की, भारत माता की। ओम नमः पार्वती पतये हर हर महादेव शंभु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः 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 सुशान्तिर्भवतु। इसके पश्चात सभी भक्तगण आरती लीजिए। आरती के पश्चात पूज्य श्री महाराज जी का आशीर्वाद तथा मंडप भेंट और जाते जाते सभी लोग हरि नाम संकीर्तन। कृष्ण कन्हैया लाल के, सीताराम राधे श्याम बोल करा, द्विदिन को मन की चोला भज करा, हरि बोल द्विदिन को मन की चोला भज करा।